शरदुदाशये साधुजात सत् सरसिजोदरा श्रीमुषादृशा सुरथनाथ ते अशुल्क दासिका वरद निघ्नतो नेह किं वद विषजलाप्ययात् व्यालराक्षसात् वर्षमारुतात् वैद्युतानलात् विषमयात्मजात् विश्वतो भयात् वृषभते वयं रक्षितामुः न खलु गोपिका नन्दनो भवान् अखिलदेहिनाम् अन्तरात्मदृ विखनसार्थितो विश्वगुप्तये सख उदेहिवान् सात्वतां कुले विरचिता भयं वृष्णदुर्यते चरणमीयुषां संस्मृतेर्भयात् करसरोरुहं कान्तकामदं शिरसि देहिना श्रीकरग्रहं व्रजजनार्तिहन् वीरयोषितां निजजनस्मया ध्वंसनस्मित भज सखे भवात् किङ्करी स्मनो जलरुहाननं चारुदर्शय प्रणतदेहिनां पापकर्षणं तृणचरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृणकुचेषुना कृन्दिरिच्छयं मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षणा विधिकरीरिमा वीरमुह्यति अदरसीदुना प्याययस्वना तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापयं श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ये भूरिदा जना प्रहसितं प्रियं प्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलं रहसि संविदो यारिदि स्पृशा कुहकनो मना शोभयन्ति चलसि यद्व्रजात् चारयन् पशून् नलिनसुन्दरं नाथ ते पदं शिलतृणाङ्कुरैः सीदतीति न कलिलतां मना कान्त गच्छति दिनपरीक्षये नीलकुन्तलैर्वनरुहाननं बिभ्रदावृतं घनरजस्वलं दर्शयन् मुहुर्मनसि न स्मरं वीरयच्छसि प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं शन्तमं च ते रमणनस्तनेश अर्पयाद्यहं सुरतवरदनं शोकनाशिनं स्वरतवेणुना शुष्टुचुम्बितम् इतररागविस्मारणं नृणां वितरवीरनस्ते धरामृतम् अटति यद्भवान् अहनिकाननं त्रुटिर्युगायते
त्वामपश्यतां कुटिलकुन्तलं श्रीमुखं च ते जड उदीक्ष्यतां पक्ष्मकृदृशां पतिसुतान्वय भ्रातृबान्धवानतिविलङ्घ्यते अञ्च्युतागता गतिविदस्तवोद्गीतमोहिता कितवयोषिता कस्त्यजेनिषि रहसि संविदं ऋच्छयोदयं प्रहसिताननं प्रेमवीक्षणं बृहदरो श्रियो वीक्ष्यधाम ते मुहुरति स्पृहा मुह्यते मन व्रजवनौकसां व्यक्तिरङ्गते व्रजिनहन्त्रलं विश्वमङ्गलं त्यजमनाक च नस्त्वस्पृहा स्पृहात्मनां स्वजनरे दृजां यन्निषूदनं यत्ते सुजातचरणाम्बुरुहं स्तनेषु भीताहासनैः प्रियदधिमहि कर्कशेषु तेनाटवीमटसीतदिव्यतेन किं स्वित् कूर्पादिभिः भ्रमति दीभा दीर्भवदायुषां नः इति गोप्य प्रगायन्तः प्रलपन्त्यश्च चित्रधा रुरुदुः सुस्वरं राजन् कृष्णदर्शन लालसा तासामाविर्चोरिः स्मयमानं मुखाम्बुजः पीताम्बरध्रस्रग्वी साक्षात् मन्मथः